ॐ श्रीगुरुभ्यो नमः। ॐ श्रीमात्रे नमः। हरिः ॐ। अथ मणिद्वीपवर्णनं। श्रीमद्देवी भागवते द्वादशस्कन्धे दशमोऽध्यायः। श्रीव्यास उवाच। ब्रह्मलोकादूर्ध्वभागे सर्वलोकोऽस्ति यश्रुतः मणिद्वीपः स एवास्ति यत्र देवी विराजते। सर्वस्मादधिको यस्मात् सर्वलोकस्ततः स्मृतः। पुरा पराम्बयैवायं कल्पितो मनसेच्छया। सर्वादौ निजवासार्थं प्रकृत्या मूलभूतया। कैलासादधिको लोको वैकुण्ठादपि चोत्तमः। गोलोकादपि सर्वस्मात् सर्वलोकोऽधिकस्मृतः। न तत्समं त्रिलोक्यां तु सुन्दरं विद्यते क्वचित्। छत्रीभूतं त्रिजगतो भवसन्तापनाशकं। छायाभूतं तदेवास्ति ब्रह्माण्डानां तु सत्तमा। बहुयोजनविस्तीर्णो गम्भीरस्तावदेव हि। मणिद्वीपस्य परितो वर्तते तु सुधोदधिः। मरुत्सङ्घट्टनोत्कीर्णतरङ्गशतसङ्कुलः। रक्ताच्छवालुकायुक्तो झषशङ्खसमाकुलः। वीचिसङ्घर्षसञ्जातलहरीकणशीतलः। नानाध्वजसमायुक्ता नानापोतगतागतैः। विराजमानः परितस्तीररत्नद्रुमो महान्। तदुत्तरमयो धातुर्निर्मितो गगने ततः। सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान्। नानाशस्त्रप्रहरणा नानायुद्धविशारदाः। रक्षकानि वसन्त्यत्र मोदमानाः समन्ततः। चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः। नानागणैः परिवृतो देवी भक्तयुतैर्नृप। दर्शनार्थं समायान्ति ये देवा जगदीशितुः। तेषां गणवसन्त्यत्र वाहनानि च तत्र हि। विमानशतसङ्घर्षघण्टास्वनसमाकुलः। हयहेशाखुराघातबधिरीकृतदिङ्मुखः। गणैः किल किलारावैर्वेत्रहस्तैश्च ताडिताः। सेवकादेव सङ्घानां भ्राजन्ते तत्र भूमिप। तस्मिन् कोलाहले राजन्न शब्दः केनचित् क्वचित्। कस्यचित् श्रूयतेऽत्यन्तं नानाध्वनिसमाकुले। पदे पदे मिष्टवारि परिपूर्णसरांसि च। वाटिका विविधा राजन् रत्नद्रुमविराजिताः। तदुत्तरं महासारधातुनिर्मितमण्डलः। सालोपरो महानस्ति गगनस्पर्शी यच्छिरः। तेजसा स्याच्छतगुणः पूर्वसालादयं परः। गोपुरद्वारसहितो बहुवृक्षसमन्वितः। या वृक्षजातयः सन्ति सर्वास्तास्तत्र सन्ति च। निरन्तरं पुष्पयुताः सदा फलसमन्विताः। नवपल्लवसंयुक्ताः परसौरभसङ्कुलाः। पनसावकुलालोध्राः कर्णिकाराश्च शिंशुपाः। देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः। लिकुचा हिङ्गुलाश्चैला लवङ्गाः कट्फला तथा। पाटलामुचुकुन्दाश्च फलिन्यो जघमेखलाः। तालास्तमाला सालाश्च कङ्कोला नागभद्रकाः। पुन्नागाः पीलवः साल्वका वै कर्पूरशाखिनः। अश्वकर्णा हस्तिकर्णास्तालपर्णाश्च दाडिमाः। गणिकाबन्धुजीवाश्च जम्बीराश्च कुरण्डकाः। चापेया बन्धुजीवाश्च तथा वै कनकद्रुमाः। काला गुरुद्रुमाश्चैव तथा चन्दनपातपाः। खर्जूरायूथिकास्तालपर्ण्यश्चैव तथेक्षवः। क्षीरवृक्षाश्च खदिराश्चिञ्चा भल्लातकास्तथा। रुचकाक्कुटजा वृक्षा बिल्ववृक्षास्तथैव च। तुलसीनां वनान्येवं मल्लिकानां तथैव च। इत्यादितरुजातीनां वनान्युपवनानि च। नानावापीशतैर्युक्तान्येवं सन्ति धराधिप। कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिताः। निर्यासस्राविणः सर्वे स्निग्धच्छायास्तरुत्तमाः। नानाऋतुभवा वृक्षा नानापक्षिसमाकुलाः। नानारसस्राविणीभिर्नदीभिरतिशोभिताः। पारावतशुकव्रातसारिकापक्षमारुतैः। हंसपक्षसमुद्भूतवातव्रातैश्च लद्रुमम्। सुगन्धग्राहिपवनपूरितं तद्वनोत्तमं। सहितं हरिणीयूथैर्धावमानैरितस्ततः। नृत्यद्बर्हिकदम्बस्य केकारावैः सुखप्रदैः। नादितं तद्वनं दिव्यं मधुस्रावि समन्ततः।